नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गत भुवादिप्रकरण पाठे भवतां समेषां श्रोतॄणां पुनः स्वागतम् अस्ति। अद्य उपसर्गादसमासेऽपि अणोपदेशस्य इति सूत्रार्थो विव्रियते। तस्य कानिचित् उदाहरणानि च प्रदर्श्यन्ते। किमर्थम् इदं सूत्रम् अत्र उपन्यस्तम् इति यदि प्रश्नः अस्ति तर्हि तद्विषये पूर्वस्मिन् पाठे अपि उक्तमेव इदानीं पुनरुच्यते। धातुपाठे केचन धातवः अणोपदेशाः सन्ति। कति सन्ति अणोपदेशाः इति स्मरन्ति भवन्तः? अणोपदेशाः णकारादयः बहूनाम् अपि संख्या भवति, बहवः सन्ति, तथापि का संख्या वर्तते? 35 धातवः सन्ति अणोपदेशाः। कियन्तः सन्ति? 35। नोपदेशाः कियन्तः सन्ति? येषां धातूनाम् उपदेशावस्थायाम् आदिः नकारः एव पठितः अस्ति, न तु णकारः। तादृशाः नोपदेशाः कियन्तः सन्ति? 8 तु ग्रन्थकारेण परिगणिताः। अणोपदेशास्त्वनर्दनाटिनाथनादनन्दनक्कन्रीनृताः अत्र 8 परिगणिताः। एतेभ्यः अन्ये अपि 3 धातवः सन्ति इति अस्माभिः पूर्वस्मिन् पाठे उक्तमेव। नलधातुः भाषार्थः निवास आच्छादने निष्क परिमाणे एते 3 चुरादिगणे पठिताः सन्ति। एतेपि नकारोपदेशाः। आहत्य 11 धातवः संजाताः नोपदेशाः। 35 अणोपदेशाः, 11 नोपदेशाः सन्ति। तत्र प्रश्नः अयं, ये अणोपदेशाः सन्ति तेषाम् अणकारस्य अणोनः इति सूत्रेण नकारादेशो विधीयते। तर्हि तेपि नकारादयः एव भवन्ति। प्रयोगदेशे नकारः एव श्रूयते। केवलं धातुपाठे उपदेशे एव णकारः श्रूयते, प्रयोगे तु णकारः न श्रूयते। यथा अणद धातुः उपदेशे णकारादिः वर्तते, किन्तु णोनः इति सूत्रेण णकारस्य नकारादेशे प्रयोगे नकारः श्रूयते। नदति, ननाद, नदिता, नदिष्यति, नदतु, अनदत्, नदेत्, नद्यात्, अनादीत्, अनदीत्, अनदिष्यति। तथैव अन्येषामपि। नम धातुः उपदेशे अणोपदेशः अस्ति, प्रयोगे नमति नकारः श्रूयते। अणु धातुः उपदेशे णकारादिः वर्तते, प्रयोगे नौति नुतः नुवन्ति नकारः श्रूयते। तथैव अन्येषां सर्वेषां। यदि सर्वेषां धातूनां प्रयोगेषु नकारः एव श्रूयते तर्हि णकारादयः 35 धातवः किमर्थम् उपदिष्टाः? येषां णकारस्य अणोनः इति सूत्रेण नत्वं विधीयते। नत्वविधानस्य का आवश्यकता? सर्वे धातवः
नकारादयः एव पठनीयाः इति प्रश्नो भवेत्। तस्यैव प्रश्नस्य समाधानं वक्तुम् इदं सूत्रम् उपस्थाप्यते। यः अणोपदेश नोपदेश इति पाठभेदः अस्ति धातूनां तस्य किं प्रयोजनम् इति प्रश्नः समाधीयते अनेन सूत्रेण। केन सूत्रेण? उपसर्गाद् असमासेऽपि अणोपदेशस्य। पूर्वं सूत्रस्य वृत्तिः वक्तव्या। सूत्रे कानि पदानि सन्ति? उपसर्गात् पंचम एकवचनान्तम्, असमासे सप्तम एकवचनान्तम्। तत्र असमासे समासो वर्तते, न समासः असमासः, तस्मिन् असमासे। अपि इति अव्ययम् अणोपदेशस्य। अणोपदेश पदे बहुव्रीहिः वर्तते, व्यधिकरण बहुव्रीहिः। अणः उपदेशे यस्मिन् स अणोपदेशः तस्य अणोपदेशस्य। षष्ठी एकवचनान्तम्। तदा सूत्रस्य अर्थः कः निर्गलितः भवति? उपसर्गात् अर्थात् उपसर्गस्थात् निमित्तात्। उपसर्गपदम् उपसर्गस्थे लाक्षणिकम्। उपसर्गस्थात् निमित्तात् परस्य अणोपदेशस्य धातोर् नस्य णः स्यात्। रसाभ्यां नोणः समानपदे इति सूत्रात्। समानपदे इति पदं विहाय अन्यत् सर्वम् अनुवर्तनीयम्। अट्कुप्वाङ्नुं व्यवायेपि इत्यपि अनुवर्त्यते। तदा अर्थो भवति धातोर्नस्य णः स्यात् समासे असमासे अपि। समासे अपि भवति अणत्व प्रवृत्तिः, असमासे अपि भवति। किमर्थम् इदम् उक्तम्? समासे अपि असमासे अपि इति। अणत्व प्रकरणे सूत्रं वर्तते पूर्वपदात् संज्ञायाम् अगः। तत्र पूर्वपदात् इति पंचम एकवचनान्तं यत् पदं तत् अग्रिमेषु सर्वेषु सूत्रेषु अनुवर्तते। कुमति च इति यावत्। मध्ये यानि यानि सूत्राणि सन्ति, प्रायः 10 सूत्राणि सन्ति, तेषु सर्वेषु पूर्वपदात् इति पदम् अनुवर्तते। तत्पदं यदि अत्रापि अनुवर्तेत पूर्वपदात् इति, तदा किं स्यात्? पूर्वपदस्थात् निमित्तात् परस्य उत्तरपदस्थस्य नस्यणत्वं स्यात्। तदा तु इदं सूत्रं समासे एव प्रवर्तेत। यतो हि पूर्वपदं समासस्य प्रथमावयवे रूढम्, उत्तरपदं समासस्य चर्मावयवे रूढम्। तेन समासे एव अस्य सूत्रस्य प्रवृत्तिः स्यात्, असमासे तु न स्यात्। इष्यते यत् अस्य सूत्रस्य प्रवृत्तिः असमासे अपि भवतु। अतः असमासे इति पदम् उक्तम्। पुनः अपि इति किमर्थम् उक्तम्? यदि अपि इति पदं न स्यात् तर्हि असमासे एव अस्य सूत्रस्य प्रवृत्तिः स्यात्, समासे न स्यात्। असमासे इति वचनात् असमासे एव इदं सूत्रं प्रवर्तेत, समासे तु न प्रवर्तेत। इष्यते किं? यत् समासेपि अस्य सूत्रस्य प्रवृत्तिः स्यात्। अतः समासे प्रवृत्त्यर्थम् अपि इति पदं दत्तम्। तेन समासे अपि भवति, असमासे अपि भवति। अतएव वृत्तौ लिखितं समासे असमासेपि। यथा समासे
इदं सूत्रं प्रवर्तते तथैव असमासे अपि प्रवर्तते। किं भवति अनेन सूत्रेण? उपसर्गस्थं यत् णत्वनिमित्तं, किमस्ति णत्वनिमित्तं? रेफः षकारश्च, तत्र उपसर्गेषु रेफ एव दृश्यते। परि परा प्र निर येषु उपसर्गेषु निमित्तं वर्तते रेफः। तस्मात् परः यः णोपदेशो धातुः, तस्य धातोः नकारस्य णोनः इति सूत्रेण संपन्नस्य आदिष्टस्य नकारस्य स्थाने णकारादेशो भवति। तेन णोपदेश फलम् आयातम्। ये धातवः णोपदेशाः सन्ति तेषां धातूनां नकारस्य उपसर्गस्थात् निमित्तात् परत्वे सति णकारादेशो भवति। यथा णद अव्यक्ते शब्दे इति धातुः णोपदेशः अस्ति, अतः अस्य धातोः नकारस्य प्र इत्यादि उपसर्गस्थात् परस्य नकारस्य णत्वं भवति। प्रनदति अत्र उपसर्गः वर्तते प्र इति, तत्स्थं निमित्तं वर्तते रेफः। तस्मात् परः धातुः वर्तते णोपदेशः णद धातुः, तस्य धातोः अवयवः वर्तते नकारः, तस्य नकारस्य णत्वं भवति। तेन रूपं जायते प्रणदति। एवं अन्येषाम् अपि केषाञ्चित् णोपदेशानां धातूनाम् उदाहरणानि देयानि। सर्वेषां तु संभवं नास्ति, बहु कालयापनं स्यात्। केषाञ्चित् उदाहरणम्, एकम् उदाहरणं णद धातोः अत्र प्रत्तमेव ग्रन्थकारेण। अन्यत् णम धातुः वर्तते, णम कस्मिन् अर्थे? प्रहुवत्वे, प्रह्वीभावः नमनं। गुरूणां पादयोः नमति छात्रः, पितॄणां पादयोः नमति सन्ततिः। तत्र नमन भावे वर्तते णोपदेशः णम धातुः। तस्य णम धातोः णोनः इति संपन्नस्य नकारस्य स्थाने प्र परि परा इत्यादिभ्यः उपसर्गेभ्यः परस्य नकारस्य णत्वं भवति। प्रणमति, प्र इति उपसर्गयोगाभावे नमति अस्ति, प्र इति उपसर्गयोगे णकारो भवति प्रणमति। एवं परिणमति, पराणमति, निर्णमति एवं प्रयोगो भवति। तथैव समासे अपि प्रणामः, प्रणमति इति असमासस्य उदाहरणं, प्रणदति इति असमासस्य उदाहरणं, प्रणामः इति समासस्य उदाहरणं। परिणामः, परिणाम शब्दे अपि स एव नम धातुः वर्तते। प्र इति उपसर्गात् परस्य नम धातुः नकारस्य णत्वे प्रणामः इति भवति। अत्र समासः वर्तते प्रशब्दस्य नाम शब्दस्य च। तथैव परिणामः इत्यत्रापि। एवमेव णीय प्रापणे णोपदेशः धातुः वर्तते, तस्यापि णोनः इति सूत्रेण आदिष्टस्य नकारस्य स्थाने णकारादेशो भवति। प्रपरा इत्यादिभ्यः उपसर्गेभ्यः यदा परो भवति तदा यथा नि धातोः रूपं भवति नयते, उभयपदी अस्ति, नयति नयते। प्र इति उपसर्गयोगे प्रणयते, परि इति उपसर्गयोगे परिणयते। असमासे, समासे प्रणयः परिणयः। अत्रापि नयः इत्यत्र नि धातुः अस्ति, नि धातोः अचि प्रत्यये नयः इति रूपं भवति। तत्र प्र परा इत्यादि उपसर्गयोगे नकारस्य णत्वं भवति। प्रणयः परिणयः इत्यादीनि रूपाणि जायन्ते। तथैव णोपदेशः धातुः वर्तते णु
स्तुतौ अदादिः वर्तते रूपं भवति नौति नौति नुतः नुवन्ति तत्र प्र इत्यादि उपसर्गयोगे नकारस्य उपसर्गाद समासे पीणोपदेशस्य इति सूत्रेण नत्वे प्रणौति प्रणौति प्रणुतः प्रणुवन्ति प्रणौसि प्रणुथः प्रणुथ प्रणौमि प्रणुवः प्रणुमः एवं रूपाणि भवन्ति। नुति शब्दः वर्तते तत्र प्र इति उपसर्गयोगे णत्वे प्रणुति इति रूपं भवति। नु धातोः क्तिनि प्रत्यये नुतिः प्र इति उपसर्गयोगे नकारस्य णत्वे प्रणुतिः। एवं अणुद धातुः वर्तते अणुद प्रेरणे अणुपदेशः तस्य लटि रूपं भवति नुदति तुदादौ वर्तते तत्र प्रपरा इत्यादि उपसर्गयोगे प्रणुदति परिणुदति एवं विधानि रूपाणि जायन्ते। उदाहरणानि केषाञ्चित् धातूनां दत्तानि एवमेव सर्वेषाम् अणोपदेशानां कियन्तः सन्ति अणोपदेशाः पञ्चत्रिंशत् तेषां सर्वेषां धातूनां णोनः इति सम्पन्नस्य नकारस्य स्थाने प्रपरा इत्यादिभ्यः उपसर्गेभ्यः परत्वे सति णकारादेशो भवति। असमासे अपि तिङन्त पदेन घटिताः प्रादयः असमस्ताः भवन्ति असमासे अपि कृदन्त प्रकृतिक सुबन्तेन घटिताः प्रादयः समस्ताः भवन्ति तत्रापि भवति। एवं च अस्य सूत्रस्य अर्थः अपि स्पष्टीकृतः उदाहरणानि अपि दत्तानि तेन अणोपदेश नोपदेश विभागः यः वर्तते तस्य फलं स्पष्टं सञ्जातम्। प्रणदति इति उदाहरणानन्तरं ग्रन्थे उदाहरणम् अस्ति प्रणिनदति। अत्र प्र इति उपसर्गात् परस्य नेर् नकारस्य णत्वं निर्दिष्टम् अस्ति। नेर् गद नद पत पद घूमास्यति हन्ति याति वाति द्राति साति वपति वहति शाम्यति चिनोति देग्धिषु च। अनेन सूत्रेण उपसर्गस्थात् निमित्तात् परस्य नेरणस्य णत्वं भवति गद नद आदिषु धातुषु परतः। अत्र नद धातुः परः अस्ति नदति प्र इति उपसर्गः अस्ति तत्र णत्व निमित्तं रेफो वर्तते तस्मात् परः निः उपसर्गः अस्ति तस्य निर्नकारस्य णत्वं भवति अत्वे कृते रूपं जायते प्रणिनदति। अत्र नद धातोः नकारस्य णत्वं उपसर्गादशमासे पीणोपदेशस्य इति सूत्रेण न भवति। किमर्थं न भवति? उपसर्गस्तु अस्ति प्र इति तत्र णत्व निमित्तं रेफः वर्तते तस्मात् परः अस्ति नद धातुः तथापि नकारस्य णत्वं किमर्थं न भवति? यथा प्रणदति इत्यत्र णत्वं जातं तथैव प्रणिनदति अत्र किमर्थं न जातं वदन्तु। मध्ये अडादि भिन्नस्य व्यवधानस्य सत्त्वात् अडादि व्यवधाने एव भवति अडादि भिन्न व्यवधाने न भवति। अडादि भिन्न व्यवहितस्य नस्य णत्वम् अत्र अडादि भिन्न व्यवधानं वर्तते णकारः टवर्गः अतः तस्य व्यवधाने णत्वं न भवति। प्रणदति इत्यत्र तु अकारस्य अटः व्यवधानम् अस्ति तद् व्यवधाने भवति। प्रणिनदति इत्यत्र णकारस्य अडादि भिन्नस्य व्यवधानं वर्तते तेन न भवति प्रणिनदति भवतु। अग्रे धातुः पठनीयः। अग्रे धातुः अस्ति अर्ध गतौ याचने च। गतौ गमने अर्थे याचने याच्यायां च अयं धातुः वर्तते। अस्य धातोः रूपाणि वक्तव्यानि। लटि अर्धति अर्धतः अर्धन्ति अर्धसि अर्धतः अर्धथ अर्धामि अर्धावः अर्धामः। विकल्पेन रेफात् परस्य
दकारस्य द्वित्वम् अपि भवितुम् अर्हति। केन सूत्रेण? अचो रहाभ्यां द्वे अचः पराभ्यां रेप हकाराभ्यां परस्य यरो द्वे आस्तः। अच वर्तते अकारः तस्मात् परः रेपो वर्तते तस्मात् परः यर वर्तते दकारः तस्य दकारस्य विकल्पेन द्वित्वं भवति। द्वित्वपक्षे दकारद्वय विशिष्टम् अपि रूपं भवितुम् अर्हति। अर्धति द्वित्वाभावे अर्धति। लटि रूपाणि जातानि। लिटि कार्य विशेषो वर्तते अत्र। अतः लिटि रूप सिद्धे प्रक्रिया वक्तव्या। अर्धधातोः परोक्षे लिट् इति लिटि लिटः स्थाने प्रथम पुरुषैक वचने तिबादेशे तिपः स्थाने परस्मैपदानां णलतु शुस्थल तुषण अल्वमा इति नलादेशे अनुबंध लोपे अर्ध अ इति स्थितौ धातोर द्वित्वे लिटि धातो रनभ्यासस्य धातोर्द्वित्वं भवति। अर्ध इत्यस्य द्वित्वे अर्ध अर्ध अ पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे हलादि शेषः इति हलादि शेषे रेप दकारयोः हलादि शेषेण लोपे किम अवशिष्टम् अ अर्ध अ। अतो आदेः इति सूत्रं पूर्वम् उक्तमस्ति। अतो आदेः अनेन सूत्रेण किं भवति? अतो आदेः इति सूत्रेण किं भवति? अभ्यासस्य आदेः अकारस्य दीर्घादेशो भवति। पूर्वम् उक्तमस्ति। तेन अभ्यासे अकारः वर्तते अत्र अ अर्ध अ। अभ्यासे कः अस्ति? अकारः तस्य दीर्घादेशो भवति। अतो गुणे इति पररूपं बाधित्वा। अन्यथा यदि अतो आदेः इति सूत्रं न स्यात् तर्हि किं भवेत्? अ अर्ध इत्यत्र अकारयोः अतो गुणे इति सूत्रेण पररूपम् एकादेशः स्यात् सवर्ण दीर्घं बाधित्वा। अ अर्ध अत्र अकारयोः अकः सवर्णे दीर्घः इति दीर्घः प्राप्तः तं बाधित्वा अतो गुणे इति सूत्रेण पररूपं प्राप्तं तदपि बाधित्वा अतो आदेः इति सूत्रेण अकारस्य अभ्यासस्थस्य दीर्घ आदेशो भवति। दीर्घादेशे कृते किं रूपं जायते? आ अर्ध अ। अस्याम् अवस्थायाम् इदं सूत्रं प्रवर्तते। किम्? अतः आदेः इति सूत्रं तु उल्लिखितं ग्रन्थकारेण अभ्यासस्य अकारस्य दीर्घो भवति। तदनन्तरं किं भवति? तस्मान् नुड् द्विहलः धातोः नुडागमार्थम् इदं सूत्रम्। अत्र सूत्रे तस्मात् इति तद् शब्दस्य पंचम्येकवचने रूपं नुड् प्रथमान्तं नुट् द्विहलः। अत्र बहुव्रीहिः समासः वर्तते। द्वौ हलौ यस्मिन् स द्विहल् तस्य द्विहलः षष्ट्येकवचनान्तम्। तर्हि सूत्रस्य अर्थः कः जातः? द्विहलो यो धातुः। द्विहल कः? धातुः। अभ्यासात् परः द्विहल कब कः भविष्यति? धातुरेव। धातु धातुर्द्वित्वं भवति। द्वित्वे कृते पूर्वरूपस्य अभ्यास संज्ञा भवति। अभ्यासात् परः धातुरेव भवितुम् अर्हति। द्विहलः कः? धातुः। अन्य पदार्थः धातुरेव। तो द्विहल यो धातुः तस्य धातोः किं भवति? नुडागमो भवति। कदा भवति? तस्मात्। तस्मात् कस्मात्? अत्र तद् शब्देन कोर्थो गृह्यते। बुद्धिस्थ परामर्शको भवति।
तद इति बुद्धौ स्थितं वक्तुः बुद्धौ स्थितं यद वस्तु तस्य वस्तुनः परामर्शको भवति तच्छब्दः ते तत्शब्देन अत्र सूत्रकारस्य बुद्धौ किमस्ति यत् पूर्वम् उक्तम् अस्ति पूर्वं किम् उक्तम् अस्ति अतः आदे इति सूत्रेण दीर्घादेशः उक्तः अस्ति तसः दीर्घादेशः बुद्धिस्थः वर्तते वक्तुः सूत्रकारस्य अतः तत्शब्देन अत्र दीर्घीभूतः आकारो गृह्यते तस्मात् तस्मात् इत्यस्य अर्थः अस्ति दीर्घीभूतात् अकारात् परस्य कस्य द्विहलो धातोः किं भवति नुडागमो भवति सूत्रस्य अर्थः संजातः दीर्घीभूतात् अकारात् परस्य द्विहलो धातोर् नुट् स्यात् घटयतु सूत्रार्थं किं रूपम् अस्ति आ अर्ध अ दीर्घीभूतः आकारः वर्तते अभ्यासे तस्मात् परः द्विहल धातुः वर्तते अर्ध धातुः एकः हल रेफः अपरः हल दकारः तस्मात् अर्ध इति धातुः द्विहल अस्ति तस्मात् कारणात् अस्य धातोः नुडागमो भवति नुट् टित् वर्तते टित्वात् यस्य विहितः तस्य आदिर्भवति आद्यन्तौ टकितौ इति सूत्रेण अर्ध इत्यस्य आदिरवयवः जायते नुट् नुटः नकारः नुटि नकारः एव अवशिष्यते आ न अर्ध अ सम्मेलने अनर्ध एवमेव रूपाणि सर्वेषु पुरुषेषु सर्वेषु वचनेषु भवन्ति आनर्द आनर्दतुः आनर्दुः आनर्दित आनर्दतुः आनर्द आनर्द आनर्दिव आनर्दिम लुटि अर्दिता अर्दितारौ अर्दितारः अर्दितासि अर्दितास्थः अर्दितास्थः अर्दितास्मि अर्दितास्वः अर्दितास्मः लृटि अर्दिश्यति अर्दिश्यतः अर्दिश्यन्ति अर्दिश्यसि अर्दिश्यतः अर्दिश्यतः अर्दिश्यामि अर्दिश्यावः अर्दिश्यामः लोटि अर्धतु अर्धतात् अर्धताम् अर्धन्तु अर्ध अर्धतात् अर्धतम् अर्धत अर्धानि अर्धाव अर्धाम अर्धानि इत्यत्रापि णत्वं न भवति कस्मात् न भवति दकार व्यवधानात् रेफात् परः दकारः अडादि व्यतिरिक्तः वर्तते अग्रे लङ् लकारः लङि आडागमो भविष्यति आडजादीनाम् इति सूत्रेण आडागमं बाधित्वा आडागमो भविष्यति आटश्च इति आटः आकारस्य धातोः आकारस्य च वृद्धिः आकारादेशो भविष्यति तर्हि रूपं भवति आर्दत् आर्दताम् आर्दन् आर्दः आर्दतम् आर्दत आर्दम् आर्दाव आर्दाम विधिलिङ्गि अर्देत अर्देताम् अर्देयुः अर्देः अर्देतम् अर्देत अर्देयम् अर्देव अर्देम आशीर्लिङ्गि अर्द्यात् अर्द्यास्ताम् अर्द्यासु अर्द्याः अर्द्यास्तम् अर्द्यास्त अर्द्यासम् अर्द्यास्व अर्द्यास्म लुङि आर्दीत् आर्दिष्टाम् आर्दिषुः आर्दीः आर्दिष्टम् आर्दिष्ट आर्दिशम् आर्दिष्व आर्दिष्म लृङि आर्दिश्यत् आर्दिश्यताम् आर्दिश्यन् आर्दिश्यः आर्दिश्यतम् आर्दिश्यत आर्दिश्यम् आर्दिश्याव आर्दिश्याम समयः जातः अस्ति तर्हि अत्रैव पाठविरामो विधेयः अग्रे नर्द इत्यादीनां धातूनाम् अग्रिमे पाठे रूपाणि वक्ष्यन्ते। ओम शान्ति शान्ति शान्ति।